ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्खम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः
ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः
ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः
ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं तु डंसं डोय् डोय् चकितं भोपकं भूयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः
ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः
ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्भोपकम्भो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ
दुडुदुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टंटटंटटंटं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं दुडंसं डोय डोय जगितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः यस्याग्रे द्राट
द्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ
यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ
यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालम् ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ
यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं टण्टटण्टटण्टं तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कं डंसं डंसं डु डंसं डोय् डोय् चकितं भोपकं भोयनालं ध्यायस्ते विप्रगाहे सवसति सवलः पातु वः चन्द्रचूडः ॐ
यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ यस्याग्रे द्राटद्राटद्रुटद्रुटममलं कण्टकण्टकण्टम् तैलं तैलं तु तैलं कुकुकुकुमं खङ्कखङ्कखङ्कम् डंसं डंसं तु डंसं डोय् डोय् चकितम्बोपकम्बो यनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः ॐ